सोमाय सोमाय नमो नमः सोमाय च सोमाय नमो नमः सोमाय च सोमाय च सोमाय सोमाय च रुद्राय रुद्राय च सोमाय सोमाय च रुद्राय रुद्राय च रुद्राय च रुद्राय च रुद्राय च रुद्राय च रुद्राय रुद्राय च नमो नमश्च रुद्राय रुद्राय च नमः च नमो नमश्च च नमस्ताम्राय ताम्राय नमश्च च नमस्ताम्राय नमस्ताम्राय ताम्राय नमो नमस्ताम्राय च ताम्राय नमो नमस्ताम्राय च ताम्राय च ताम्राय ताम्राय चारुणाय रुणाय च ताम्राय ताम्राय चारुणाय चारुणाय रुणाय च चारुणाय च चारुणाय च चारुणाय च अरुणाय च चारुणाय रुणाय च नमो नमश्चारुणाय रुणाय च नमः च नमो नमश्च च नमः शङ्गाय शङ्गाय नमश्च च नमः शङ्गाय नमः शङ्गाय शङ्गाय नमो नमः शङ्गाय च शङ्गाय नमो नमः शङ्गाय च शङ्गाय च शङ्गाय शङ्गाय च पशुपतये पशुपतये च शङ्गाय शङ्गाय च पशुपतये च पशुपतये पशुपतये च पशुपतये च पशुपतये च पशुपतये च पशुपतये च पशुपतये पशुपतये च नमो नमश्च पशुपतये पशुपतये च नमः पशुपतय इति पशुपतये च नमो नमश्च च नम उग्रायोग्राय नमश्च च नम उग्राय नम उग्रायोग्राय नमो नम उग्राय च चोग्राय नमो नम उग्राय च उग्राय च चोग्रायोग्राय च भीमाय भीमाय चोग्रायोग्राय च भीमाय भीमाय च भीमाय च भीमाय च भीमाय च भीमाय च भीमाय भीमाय च नमो नमश्च भीमाय भीमाय च नमः च नमो नमश्च च नमो अग्रे वधाय नमश्च च नमो अग्रे वधाय नमो अग्रे वधाय नमो नमो अग्रे वधाय च चाग्रे वधाय नमो नमो अग्रे वधाय च अग्रे वधाय च चाग्रे वधाय अग्रे वधाय च दूरे वधाय चाग्रे वधाय अग्रे वधाय च दूरे वधाय अग्रे वधायेत्यग्रे वधाय च दूरे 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 वधाय च नमो नमश्च दूरे वधाय च नमः दूरे वधायेति दूरे वधाय च नमो नमश्च च नमो हन्त्रे हन्त्रे नमश्च च नमो हन्त्रे हन्त्रे नमो नमो हन्त्रे च हन्त्रे नमो नमो हन्त्रे च हन्त्रे हन्त्रे च हनीयसे च हन्त्रे हन्त्रे च हनीयसे हनीयसे च हनीयसे च हनीयसे च हनीयसे च हनीयसे च हनीयसे हनीयसे च नमो नमश्च हनीयसे हनीयसे च नमः च नमो नमश्च च नमो वृक्षेभ्यो वृक्षेभ्यो नमश्च च नमो वृक्षेभ्यः नमो वृक्षेभ्यो वृक्षेभ्यो नमो नमो वृक्षेभ्यो हरिकेशेभ्यो हरिकेशेभ्यो वृक्षेभ्यो नमो नमो वृक्षेभ्यो हरिकेशेभ्यः। वृक्षेभ्यो हरिकेशेभ्यो हरिकेशेभ्यो वृक्षेभ्यो वृक्षेभ्यो हरिकेशेभ्यो नमो नमो हरिकेशेभ्यो वृक्षेभ्यो वृक्षेभ्यो हरिकेशेभ्यो नमः। हरिकेशेभ्यो नमो नमो हरिकेशेभ्यो हरिकेशेभ्यो नमस्ताराय ताराय नमो हरिकेशेभ्यो हरिकेशेभ्यो नमस्ताराय। हरिकेशेभ्य इति हरिकेशेभ्यः नमस्ताराय ताराय नमो नमस्ताराय नमो नमस्ताराय नमो नमस्ताराय नमः। ताराय नमो नमस्ताराय ताराय नमः शम्भवे शम्भवे नमस्ताराय ताराय नमः शम्भवे। नमः शम्भवे शम्भवे नमो नमः शम्भवे च शम्भवे नमो नमः शम्भवे च शम्भवे च शम्भवे शम्भवे च मयो भवे च शम्भवे शम्भवे च मयो भवे। शम्भव इति शम्भवे च मयो भवे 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 च नमो नमश्च मयो भवे च नमः। मयो भव इति मयः भवे च नमो नमश्च च नमः शङ्कराय शङ्कराय नमश्च च नमः शङ्कराय नमः शङ्कराय शङ्कराय नमो नमः शङ्कराय च शङ्कराय नमो नमः शङ्कराय च शङ्कराय च शङ्कराय शङ्कराय च मयस्कराय मयस्कराय च शङ्कराय शङ्कराय च मयस्कराय शङ्करायेति शङ्कराय च मयस्कराय मयस्कराय च मयस्कराय च मयस्कराय च मयस्कराय च मयस्कराय च मयस्कराय मयस्कराय च नमो नमश्च मयस्कराय मयस्कराय च नमः। मयस्करायेति मयः कराय च नमो नमश्च च नमः शिवाय शिवाय नमश्च च नमः शिवाय नमः शिवाय शिवाय नमो नमः शिवाय च शिवाय नमो नमः शिवाय च शिवाय च शिवाय शिवाय च शिवतराय शिवतराय च शिवाय शिवाय च शिवतराय च शिवतराय शिवतराय च शिवतराय च शिवतराय च शिवतराय च शिवतराय च शिवतराय शिवतराय च नमो नमश्च शिवतराय शिवतराय च नमः। शिवतरायेति शिवतराय च नमो नमश्च च नमस्तीर्थ्याय तीर्थ्याय नमश्च च नमस्तीर्थ्याय। त्र्यम्बकं यजामह इत्याह मृत्योर्मुक्षीयमामृतादिति वा वैतदाह। उत्किरन्ति भगस्य लीप्सन्ते भूते कृत्वा सजन्ति यथा जनय्यते वसङ्करोति तादृगेव तत्। एष ते रुद्रभाग इत्याह निरवत्यै अप्रतीक्षमायन्ति अपः परिषिञ्चति रुद्रस्यान्तर्हित्यै प्रवा एते एस्माल्लोकाच्यवन्ते ये प्र्यम्बकैश्चरन्ति आदित्यम् चरुम् पुनरेत्य निर्वपति। इयम् वा अदितिः अस्यामेव प्रतितिष्ठन्ति। आभिर्गीर्भिर्यदतो न ऊनमाप्याजय हरिवो वर्धमानः। यदा स्तोतृभ्यो महि गोत्रारुचासि भूयिष्ठभाजो अधते स्याम। ब्रह्म प्रावादिष्मतन्नो माहासीत्। ॐ शान्तिः शान्तिः शान्तिः। त्र्यम्बकम् यजामहे सुगन्धिम् पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीरमामृतात्। त्र्यम्बकम् यजामहे त्र्यम्बकम् त्र्यम्बकम् यजामहे सुगन्धिगम् सुगन्धिम् यजामहे त्र्यम्बकम् त्र्यम्बकम् यजामहे सुगन्धिम् त्र्यम्बकमिति त्र्यम्बकम् यजामहे सुगन्धिगम् सुगन्धिम् यजामहे सुगन्धिम् पुष्टिवर्धनम् पुष्टिवर्धनगम् सुगन्धिम् यजामहे सुगन्धिम् पुष्टिवर्धनम् सुगन्धिम् पुष्टिवर्धनम् पुष्टिवर्धनगम् सुगन्धिगम् सुगन्धिम् पुष्टिवर्धनम् सुगन्धिमिति सुगन्धिम् पुष्टिवर्धनमिति पुष्टिवर्धनम् उर्वारुकमिवेवोर्वारुकमुर्वारुकमिव बन्धनात् बन्धनादिवोर्वारुकमुर्वारुकमिव बन्धनात् इव बन्धनात् बन्धनादिवेव बन्धनान् मृत्योर्मृत्योर्बन्धनादिवेव बन्धनान् मृत्योः बन्धनान् मृत्योर्मृत्योर्बन्धनात् बन्धनान् मृत्योर्मुक्षीरमुक्षीर मृत्योर्बन्धनात् बन्धनान् मृत्योर्मुक्षीर मृत्योर्मुक्षीर मुक्षीर मृत्योर्मृत्योर्मुक्षीर मामुक्षीर मृत्योर्मृत्योर्मुक्षीर मा मुक्षीर मामुक्षीर मुक्षीर मामृतादमृतान् मामुक्षीर मुक्षीर मामृतात् मामृतादमृतान् मामृतात् अमृतादित्यमृतात्। शञ्च चषगुम् शञ्च मे चषगुम् शञ्च मे च मे च मे मयो मयो मे च मे मयः मे मयो मयो मे मयश्च च मयो मे मयश्च मयश्च च मयो मयश्च मे च मयो मयश्च मे च मे प्रियम् प्रियम् मे च मे प्रियम् मे प्रियम् प्रियम् मे प्रियम् च प्रियम् मे प्रियम् च प्रियम् प्रियम् च मे च प्रियम् प्रियम् च मे च मे नु कामो मे च मे नु कामः मे नु कामो मे नु कामश्च चानुकामो मे नु कामश्च अनुकामश्च चानुकामो नुकामश्च मे चानुकामो नुकामश्च मे अनुकाम इत्यनुकामः च मे च मे कामः कामो मे च मे कामः मे कामः कामो मे कामश्च च कामो मे कामश्च कामश्च च कामः कामश्च मे च कामः कामश्च मे च मे सौमनसः सौमनसो मे च मे सौमनसः मे सौमनसः सौमनसो मे सौमनसश्च च सौमनसो मे सौमनसश्च सौमनसश्च च सौमनसः सौमनसश्च मे च सौमनसः सौमनसश्च मे च मे भद्रम् भद्रम् मे च मे भद्रम् मे भद्रम् भद्रम् मे भद्रम् च भद्रम् मे भद्रम् च भद्रम् भद्रम् च मे च भद्रम् भद्रम् च मे च मे च मे श्रेयः मे च मे श्रेयः मे श्रेयः मे श्रेयश्च च श्रेयो मे श्रेयश्च श्रेयश्च च श्रेयश्च मे च श्रेयश्च मे च मे वस्यो मे च मे वस्यः मे वस्यो मे वस्यश्च च वस्यो मे वस्यश्च वस्यश्च च वस्यो वस्यश्च मे च वस्यो वस्यश्च मे च मे यशो मे च मे यशः मे यशो मे यशश्च च यशो मे यशश्च यशश्च च यशो यशश्च मे च यशो यशश्च मे च मे भगो मे च मे भगः मे भगो मे भगश्च च भगो मे भगश्च भगश्च च भगो भगश्च मे च भगो भगश्च मे च मे द्रविणम् मे च मे द्रविणम् मे द्रविणम् मे द्रविणम् च द्रविणम् मे द्रविणम् च द्रविणम् च द्रविणम् च मे च द्रविणम् च मे च मे यन्ता मे च मे यन्ता मे यन्ता मे यन्ता च यन्ता मे यन्ता च यन्ता च यन्ता च मे च यन्ता च मे च मे धर्ता मे च मे धर्ता मे धर्ता मे धर्ता च धर्ता मे धर्ता च धर्ता च धर्ता च मे च धर्ता च मे च मे क्षेमः क्षेमो मे च मे क्षेमः मे क्षेमः क्षेमो मे क्षेमश्च च क्षेमो मे क्षेमश्च क्षेमश्च च क्षेमः क्षेमश्च मे च क्षेमः क्षेमश्च मे च मे धृतिर्धृतिम् मे च मे धृतिः मे धृतिर्धृतिम् मे धृतिश्च च धृतिम् मे धृतिश्च धृतिश्च च धृतिर्धृतिश्च मे च धृतिर्धृतिश्च मे च मे विश्वम् मे च मे विश्वम् मे विश्वम् मे विश्वम् च विश्वम् मे विश्वम् च विश्वम् च विश्वम् च मे च विश्वम् च मे च मे महो मे च मे महः मे महो मे महश्च च महो मे महश्च महश्च च महो महश्च मे च महो महश्च मे च मे संविन्मे च मे संवित् मे संविन्मे मे संविच्च च संविन्मे मे संविच्च संविच्च च संविच्च मे च संविच्च मे संविदिति संवित् च मे च मे ज्ञात्रम् मे च मे ज्ञात्रम् मे ज्ञात्रम् मे ज्ञात्रम् च ज्ञात्रम् मे ज्ञात्रम् च ज्ञात्रम् च ज्ञात्रम् च मे च ज्ञात्रम् च मे च मे सूर्मे च मे सूः मे सूर्मे मे सूश्च च सूर्मे मे सूश्च सूश्च च सूश्च मे च सूश्च मे च मे प्रसूः प्रसूर्मे च मे प्रसूः। मे प्रसूः प्रसूर्मे मे प्रसूश्च च प्रसूर्मे मे प्रसूश्च प्रसूश्च च प्रसूः प्रसूश्च मे च प्रसूः प्रसूश्च मे प्रसूरिति प्रसूः च मे च मे सीरगुं सीरं मे च मे सीरम् मे सीरगुं सीरं मे सीरं च सीरं मे सीरं च सीरगुं सीरं च मे च सीरगुं सीरं च मे च मे लयो लयो मे च मे लयः मे लयो लयो मे लयश्च च लयो मे लयश्च लयश्च च लयो लयश्च मे च लयो लयश्च मे च मरुतमृतं मे च मरुतम् मरुतमृतं मे मरुतं च चर्तं मे मरुतं च ऋतं च चर्तमृतं च मे चर्तमृतं च मे च मे मृतममृतं मे च मे मृतम् मे मृतममृतं मे मृतं च चामृतं मे मृतं च अमृतं च चामृतममृतं च मे चामृतममृतं च मे च मे जक्ष्ममजक्ष्मं मे च मे जक्ष्मम् मे जक्ष्ममजक्ष्मं मे जक्ष्मं च चाजक्ष्मं मे जक्ष्मं च अजक्ष्मं च चाजक्ष्ममजक्ष्मं च मे चाजक्ष्ममजक्ष्मं च मे च मे नामयत नामयन् मे च मे नामयत् मे नामयत नामयन् मे नामयच्च चानामयन् मे नामयच्च अनामयच्च चानामयत नामयच्च मे चानामयत नामयच्च मे च मे जीवातुर्जीवातुर्मे च मे जीवातुः मे जीवातुर्जीवातुर्मे मे जीवातुश्च च जीवातुर्मे मे जीवातुश्च जीवातुश्च च जीवातुर्जीवातुश्च मे च जीवातुर्जीवातुश्च मे च मे दीर्घायुत्वम् दीर्घायुत्वम् मे च मे दीर्घायुत्वम् मे दीर्घायुत्वम् दीर्घायुत्वम् मे दीर्घायुत्वम् च दीर्घायुत्वम् मे दीर्घायुत्वम् च दीर्घायुत्वम् च दीर्घायुत्वम् दीर्घायुत्वम् च मे च दीर्घायुत्वम् दीर्घायुत्वम् च मे दीर्घायुत्वमिति दीर्घायुत्वम् च मे च मे न मित्रमनमित्रम् मे च मे न मित्रम् मे न मित्रमनमित्रम् मे न मित्रम् च चानमित्रम् मे न मित्रम् च अनमित्रम् च चानमित्रमनमित्रम् च मे चानमित्रमनमित्रम् च मे च मे भजमभजम् मे च मे भजम् मे भजमभजम् मे भगम् च चाभजम् मे भगम् च अभजम् च चाभजमभजम् च मे चाभजमभजम् च मे च मे सुगगम् सुगम् मे च मे सुगम् मे सुगगम् सुगम् मे सुगम् च सुगम् मे सुगम् च सुगम् च सुगगम् सुगम् च मे च सुगगम् सुगम् च मे सुगमिति सुगम् च मे च मे शगनगम् शगनम् मे च मे शगनम् मे शगनगम् शगनम् मे शगनम् च शयनम् मे शयनम् च शयनम् च शयनगम् शयनम् च मे च शयनगम् शयनम् च मे च मे सूषा सूषा मे च मे सूषा मे सूषा सूषा मे सूषा च सूषा मे सूषा च सूषा सूषा च मे च सूषा सूषा च मे सूषेति सु उषा। च मे च मे सुदिनगम् सुदिनम् मे च मे सुदिनम् मे सुदिनगम् सुदिनम् मे सुदिनम् च सुदिनम् मे सुदिनम् च सुदिनम् च सुदिनगम् सुदिनम् च मे च सुदिनगम् सुदिनम् च मे सुदिनमिति सुदिनम् च मे च मे म इति मे। एष वै विभुर्नाम यज्ञः सर्वगम् ह वै तत्र विभुभवति यत्रैतेन यज्ञेन यजन्ते। एष वै प्रभुर्नाम यज्ञः सर्वगम् ह वै तत्र प्रभुभवति यत्रैतेन यज्ञेन यजन्ते। एष वा ऊर्जस्वान्नाम यज्ञः सर्वगम् ह वै तत्रोर्जस्वद्भवति यत्रैतेन यज्ञेन यजन्ते। एष वै पयस्वान्नाम यज्ञः सर्वगम् ह वै तत्र पयस्वद्भवति यत्रैतेन यज्ञेन यजन्ते। एष वै विधृतो नाम यज्ञः सर्वगम् ह वै तत्र विधृतम् भवति यत्रैतेन यज्ञेन यजन्ते। एष वै व्यावृत्तो नाम यज्ञः सर्वगम् ह वै तत्र व्यावृत्तम् भवति यत्रैतेन यज्ञेन यजन्ते। एष वै प्रतिष्ठितो नाम यज्ञः सर्वगम् ह वै तत्र प्रतिष्ठितम् भवति यत्रैतेन यज्ञेन यजन्ते। एष वै तेजस्वी नाम यज्ञः सर्वगम् ह वै तत्र तेजस्वी भवति यत्रैतेन यज्ञेन यजन्ते। एष वै ब्रह्मवर्चसी नाम यज्ञः आह वै तत्र ब्राह्मणो ब्रह्मवर्चसी जायते यत्रैतेन यज्ञेन यजन्ते। एष वा अतिव्याधी नाम यज्ञः आह वै तत्र राजन्योऽतिव्याधी जायते यत्रैतेन यज्ञेन यजन्ते। एष वै दीर्घो नाम यज्ञः दीर्घायुषो ह वै तत्र मनुष्या भवन्ति यत्रैतेन यज्ञेन यजन्ते। एष वै क्लृप्तो नाम यज्ञः कल्पते ह वै तत्र प्रजाभ्यो योगक्षेमः यत्रैतेन यज्ञेन यजन्ते। आभिर्गीर्भिर्यदतो न ऊनमाप्यायज हरिवो वर्धमानः यदा स्तोतृभ्यो महि गोत्रारुजासि भूरिष्ठभाजो अध ते स्याम ब्रह्म प्रावादिष्मतन्नो माहासीत्। ॐ शान्तिः शान्तिः शान्तिः। ॐ गणानाम् त्वा गणपतिगम् हवामहे गणपतिमिति गणपतिम् हवामहे कविम् कवीनामुपमश्रवस्तमम् उपमश्रवस्तममित्युपमश्रवः तमम् ज्येष्ठराजम् ब्रह्मणाम् ज्येष्ठराजमिति ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणः। ब्रह्मणस्पते पत आनः न शृण्वन्नोतिभिः ऊतिभिः सीद ऊतिभिरित्यूतिभिः सीद सादनम् सादनमिति सादनम्। नमो हिरण्यबाहवे नमः। सेनान्ये नमः। दिशाम् च पतये नमः। नमो वृक्षेभ्यो नमः। हरिकेशेभ्यो नमः। पशूनाम् पतये नमः। नमः सस्पिञ्जराय नमः। त्रिषीमते नमः। पथीनाम् पतये नमः। नमो बभ्रुषाय नमः। दिव्याधिने नमः। अन्नानाम् पतये नमः। नमो हरिकेशाय नमः। उपवीतिने नमः। पुष्टानाम् पतये नमः। नमो भवस्य हेत्यै नमः। जगताम् पतये नमः। नमो रुद्राय नमः। आतताविने नमः। क्षेत्राणाम् पतये नमः। नमः सूताय नमः। अहन्त्याय नमः। वनानाम् पतये नमः। नमो रोहिताय नमः। स्थपतये नमः। वृक्षाणाम् पतये नमः। नमो मन्त्रिणे नमः। वाणिजाय नमः। कक्षाणाम् पतये नमः। नमो भुवन्तये नमः। वारिवस्कृताय नमः। ओषधीनाम् पतये नमः। नम उच्चैर्घोषाय नमः। आक्रन्दगते नमः। पत्तीनाम् पतये नमः। नमः कृत्स्नवीताय नमः। धावते नमः। सत्त्वनाम् पतये नमः। नमः सहमानाय नमः। निव्याधिने नमः। आव्याधिनीनाम् पतये नमः। नमः ककुभाय नमः। निषङ्गिणे नमः। स्तेनानाम् पतये नमः। नमो निषङ्गिणे नमः। इषुधिमते नमः। तस्कराणाम् पतये नमः। नमो वञ्चते नमः। परिवञ्चते नमः। स्ताजूनाम् पतये नमः। नमो निचेरवे नमः। परिचराय नमः। अरण्यानाम् पतये नमः। नमः सृकाविभ्यो नमः। जिघागंसभ्यो नमः। मुष्णताम् पतये नमः। नमोऽसिमद्भ्यो नमः। नक्तञ्चरभ्यो नमः। प्रकृन्तानाम् पतये नमः। नम उष्णीषिणे नमः। गिरिचराय नमः। कुलुञ्चानाम् पतये नमः। नम इषुमद्भ्यो नमः। धन्वाविभ्यश्च नमः। वो नमः। नम आतन्वानेभ्यो नमः। प्रतिदधानेभ्यश्च नमः। वो नमः। नम आगच्छद्भ्यो नमः। विसृजद्भ्यश्च नमः। वो नमः। नमोऽस्यद्भ्यो नमः। विद्यद्भ्यश्च नमः। वो नमः। नम आसीनेभ्यो नमः। शयानेभ्यश्च नमः। वो नमः। नमः स्वपद्भ्यो नमः। जाग्रद्भ्यश्च नमः। वो नमः। नमस्तिष्ठद्भ्यो नमः। धावद्भ्यश्च नमः। वो नमः। नमः सभाभ्यो नमः। सभापतिभ्यश्च नमः। वो नमः। नमो अश्वेभ्यो नमः। अश्वपतिभ्यश्च नमः। वो नमः। नम आव्याधिनेभ्यो नमः। विविध्यन्तेभ्यश्च नमः। वो नमः। नम उगणाभ्यो नमः। त्रिगंहतीभ्यश्च नमः। वो नमः। नमो गृत्सेभ्यो नमः। गृत्सपतिभ्यश्च नमः। वो नमः। नमो व्रातेभ्यो नमः। व्रातपतिभ्यश्च नमः। वो नमः। नमो गणेभ्यो नमः। गणपतिभ्यश्च नमः। वो नमः। नमो विरूपेभ्यो नमः। विश्वरूपेभ्यश्च नमः। वो नमः। नमो महद्भ्यो नमः। क्षुल्लकेभ्यश्च नमः। वो नमः। नमो रथिभ्यो नमः। अरथेभ्यश्च नमः। वो नमः। नमो रथेभ्यो नमः। रथपतिभ्यश्च नमः। वो नमः। नमः सेनाभ्यो नमः। सेनानिभ्यश्च नमः। वो नमः। नमः क्षत्रुभ्यो नमः। सङ्ग्रहीतृभ्यश्च नमः। वो नमः। नमस्तक्षभ्यो नमः। रथकारेभ्यश्च नमः। वो नमः। नमः कुलालेभ्यो नमः। कर्मारेभ्यश्च नमः। वो नमः। नमः पुञ्जिष्टेभ्यो नमः। निषादेभ्यश्च नमः। वो नमः। नम इषुकृद्भ्यो नमः। धन्वकृद्भ्यश्च नमः। वो नमः। नमो मृगयुभ्यो नमः। श्वनिभ्यश्च नमः। वो नमः। नमः श्वभ्यो नमः। श्वपतिभ्यश्च नमः। वो नमः। नमो भवाय च नमः। रुद्राय च नमः। नमः शर्वाय च नमः। पशुपतये च नमः। नमो नीलग्रीवाय च नमः। शितिकण्ठाय च नमः। नमः कपर्दिने च नमः। व्युक्तकेशाय च नमः। नमः सहस्राक्षाय च नमः। शतधन्वने च नमः। नमो गिरिशाय च नमः। शिपिविष्टाय च नमः। नमो मीढुष्टमाय च नमः। पिशुमते च नमः। नमो ह्रस्वाय च नमः। वामनाय च नमः। नमो बृहते च नमः। वर्षीयसे च नमः। नमो वृद्धाय च नमः। संवृध्वने च नमः। नमो अग्रिजाय च नमः। प्रथमाय च नमः। नम आशवे च नमः। अजिराय च नमः। नमः शीघ्रिजाय च नमः। शीभ्याय च नमः। नम ऊर्म्याय च नमः। अवस्वन्याय च नमः। नमः स्रोतस्याय च नमः। दीप्याय च नमः। नमो ज्येष्ठाय च नमः। कनिष्ठाय च नमः। नमः पूर्वजाय च नमः। अपरजाय च नमः। नमो मध्यमाय च नमः। अपगल्भाय च नमः। नमो जघन्याय च नमः। बुद्धिजाय च नमः। नमः सोऽभ्याय च नमः। प्रतिसर्याय च नमः। नमो याम्याय च नमः। क्षेम्याय च नमः। नम उर्वर्याय च नमः। खल्याग च नमः। नमः श्लोक्याग च नमः। अवसान्याग च नमः। नमो वन्याग च नमः। कक्ष्याग च नमः। नमः श्रवाग च नमः। प्रतिश्रवाग च नमः। नम आशुषेणाय च नमः। आशुरथाय च नमः। नमः शूराग च नमः। अवभिन्दते च नमः। नमो वर्मिणे च नमः। वरूथिने च नमः। नमो बिल्मिने च नमः। कवचिने च नमः। नमः श्रुताग च नमः। श्रुतसेनाग च नमः। नमो दुन्दुभ्याग च नमः। आहनन्याग च नमः। नमो धृष्णवे च नमः। प्रमृषाग च नमः। नमो दूताय च नमः। प्रहिताय च नमः। नमो निषङ्गिणे च नमः। इषुधिमते च नमः। नमस्तीक्ष्णे च वे च नमः। आयुधिने च नमः। नमः स्वायुधाय च नमः। सुधन्वने च नमः। नमः श्रुत्याय च नमः। पथ्याय च नमः। नमः काट्याय च नमः। नीप्याय च नमः। नमः सोद्याय च नमः। सरस्याय च नमः। नमो नाद्याय च नमः। वैशन्ताय च नमः। नमः कोप्याय च नमः। अवट्याय च नमः। नमो वर्ष्याय च नमः। अवर्ष्याय च नमः। नमो मेघ्याय च नमः। विद्युत्याय च नमः। नम ईध्रियाय च नमः। आतप्याय च नमः। नमो वात्याय च नमः। रेष्मिजाय च नमः। नमो वास्तव्याय च नमः। वास्तुपाय च नमः। नमः सोमाय च नमः। रुद्राय च नमः। नमस्ताम्राय च नमः। अरुणाय च नमः। नमः शङ्गाय च नमः। पशुपतये च नमः। नम उग्राय च नमः। भीमाय च नमः। नमो अग्रे वधाय च नमः। दूरे वधाय च नमः। नमो हन्त्रे च नमः। हनीयसे च नमः। नमो वृक्षेभ्यो नमः। हरिकेशेभ्यो नमः। नमस्ताराय नमः। नमः शम्भवे च नमः। मयो भवे च नमः। नमः शङ्कराय च नमः। मयस्कराय च नमः। नमः शिवाय च नमः। शिवतराय च नमः। नमस्तीर्थ्याय च नमः। कोल्याय च नमः। नमः पार्याय च नमः। अवार्याय च नमः। नमः प्रतरणाय च नमः। उत्तरणाय च नमः। नम आतार्याय च नमः। आलाद्याय च नमः। नमः शष्प्याय च नमः। फेन्याय च नमः। नमः सिकत्याय च नमः। प्रवाह्याय च नमः। नम इरिण्याय च नमः। प्रपथ्याय च नमः। नमः किगुंशिलाय च नमः। क्षगणाय च नमः। नमः कपर्दिने च नमः। पुलस्तजे च नमः। नमो गोष्ठ्याय च नमः। गृह्याय च नमः। नमस्तल्प्याय च नमः। गेह्याय च नमः। नमः काट्याय च नमः। गह्वरेष्ठाय च नमः। नमो हृदय्याय च नमः। निवेष्ट्याय च नमः। नमः पागुंसव्याय च नमः। रजस्याय च नमः। नमः शुष्क्याय च नमः। हरित्याय च नमः। नमो लोप्याय च नमः। उलप्याय च नमः। नम ऊर्व्याय च नमः। सूर्म्याय च नमः। नमः पर्ण्याय च नमः। पर्णशद्याय च नमः। नमोपगुरवाणाय च नमः। अभिघ्नते च नमः। नम आक्षिदते च नमः। प्रक्षिदते च नमः। नमो वो नमः। किरिकेभ्यो नमः। देवानागं हृदयेभ्यो नमः। नमो विक्रीडकेभ्यो नमः। नमो विचिन्वत्केभ्यो नमः। नम आनिर्हतेभ्यो नमः। नम आमीवत्केभ्यो नमः। निधनपतये नमः। निधनपतान्तिकाय नमः। ऊर्ध्वाय नमः। ऊर्ध्वलिङ्गाय नमः। हिरण्याय नमः। हिरण्यलिङ्गाय नमः। सुवर्णाय नमः। सुवर्णलिङ्गाय नमः। दिव्याय नमः। दिव्यलिङ्गाय नमः। भवाय नमः। भवलिङ्गाय नमः। शर्वाय नमः। शर्वलिङ्गाय नमः। शिवाय नमः। शिवलिङ्गाय नमः। ज्वलाय नमः। ज्वललिङ्गाय नमः। आत्माय नमः। आत्मलिङ्गाय नमः। परमाय नमः। परमलिङ्गाय नमः। एतत्सोमस्य सूर्यस्य सर्वलिङ्गग्रस्थापयति पाणिमन्त्रम् पवित्रम्। श्रीसाम्ब परमेश्वराय नमः।